अंगारक कवचम् अस्य श्री अंगारक कवच स्तोत्र मंत्रस्य कश्यप रुचिः अनुष्टुप् छन्दः अंगारको देवता भौम प्रीत्यर्थे जपे विनियोगः रक्तांबरो रक्तबपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षोन्मुखं वै धरणीसुतः श्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धरासुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैवं सर्वसम्पत्प्रदं शुभं भक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगा बन्धविमोक्षं च सत्यमेतन्न संशयः।